अपनी सिंधी भाषा में मैं उसको संस्कृत में पढ़कर समझाऊंगा। अस्मिन् ग्रामे कश्चन जा बालक अस्ति, स अध्ययनस्य विषये अल्पबलः अस्ति, किन्तु धैर्य तपस्या महानम् अस्ति च। प्रतिदिनं प्रातःकाले उत्तिष्ठान् 9 घण्टे यावत् अध्ययनं करोति स्म। गुरुजनानां वचनानि स ध्यानपूर्वकं शृणोति स्म। कदाचित् विद्यालये परीक्षा अस्ति, सर्वे अब्रुवं त्वं कथनम् उत्तीर्णं भविष्यसि, किन्तु बालकः न श्रुतवान्। परीक्षादिनं स सम्यक् लिखित्वा परिणामे अग्देश प्रथमस्थानं प्राप्तवान्। ग्रामवासिनः इष्टः अभवत्। बालकः अवदत् परिश्रमस्य पुरतः दैवम् अपि नमः। धन्यवाद।